नमस्ते शुभ संध्या। कॉन्ट्रैक्ट हाई स्कूल टीचर 2022 निमंते जो संस्कृत विद्यार्थी माने प्रिपरेशन करूछंती सेमानंग निमंते आज सेसन टी बहुत इंपोर्टेंट अटे कहीं ना यही सेसन में आम डिस्कसन करवा जो संस्कृत पेडागोजी पार्ट रही ता सहित संस्कृत टीचिंग मेथड रही ताहार यूनिट 1 जार ना रही संस्कृत भाषा या महत्व बहुत इंपोर्टेंट पार्ट अटे। यही पार्ट्रु पूर्वर जितेबाला 60 मार्क रही से समय कम से कम 2 ରୁ 3 मार्क प्रश्न रोला एवं 100 मार्क सिलेबस निश्चित रूप से 4 ରୁ 5 मार्क क्वेश्चन रही संभावना रोचे। तो डिस्कसन करवा ये पार्ट संस्कृत भाषार महत्व कौन रही एवं खास करके विश्व स्तर में संस्कृतर प्रभाव कौन रही सब विषय वर्तमान समय डिस्कसन करवा। पूर्व आम मैंने संस्कृत पेडागोजी संपर्क में बहुत किसी वीडियो बनई सारचु। तो जदि आपण मैंने से वीडियो गुड़ी देखी ना आई बटन लिंक अच्छी क्लिक करके से वीडियो गुड़ी को विजिट करें। तो ये रही आम शिक्षादान पद्धति किसी पार्ट अटे। यूनिट 1 रे जो देखा ताहले संस्कृत शिक्षण सामान्य महत्व एवं उद्देश्य सेपरी भाव में माध्यमिक स्तर संस्कृत शिक्षा या महत्व संस्कृत शिक्षा सुगम कौशलम जहाँ रही श्रवणम वाचनम पठनम लेखनम यही सब विषय आगु डिस्कसन करवा। किंतु आज वीडियो केवल हम डिस्कसन करवा संस्कृत शिक्षण से सामान्य उद्देश्य अथवा संस्कृत भाषा महत्व संपर्क में केवल प्रारंभ कुर्मः। यदि पश्यामः वयं भारते केवलं 82 भाषया जनाः वार्तालापं कुर्वन्ति। एका संख्या एवं भवन्तः द्रष्टुम् अर्हन्ति। या संख्या अस्ति 782 82,700 भाषया जनाः केवलं वार्तालापं कुर्वन्ति। अर्थात भाषा मनोवैज्ञानिकानां मतानुसारं प्रति 10 किलोमीटर अनन्तरमेव भाषा परिवर्तनं भवति। उत्कले एव पश्यन्ति चेत् उत्कले एव भव्य भाषा सन्ति। जनाः उड़िया भाषया वदन्ति, सम्बलपुरी भाषया वदन्ति, कोई भाषया वदन्ति। आदिवासीनां भाषा भिन्ना अस्ति एव। पुरी जनानां भाषा कथने शैली भिन्ना भवति। अतः वयं वक्तुं पारयामः भारते बहव्यः भाषा सन्ति। एतत्तु केवलं सर्वकारस्य गणनानुसारम् एकम् अङ्कः अस्ति। अन्यथा इतोपि भाषाः सन्ति इति वयं चिन्तयामः। बहुभाषीय देशम् अस्माकं वर्तते। अतः 782 भाषा अस्माकं भारते केवलं सर्वकारस्य गणनानुसारं वर्तते। इतोपि बहव्यः भाषा सन्ति एव। किन्तु तेषु अपि नाम 782 भाषातः अपि 63 भाषाः इत्युक्ते वक्तुं शक्नुमः क्षम्यतां 37 क्षम्यतां 63 नास्ति 37 भाषाः सन्ति। या भाषाः अणभारतीय भाषा अर्थात् भारतात् इतरदेशे एताः भाषाः प्रचलन्ति। यथा आङ्ग्लभाषा भवतु, जर्मनी भाषा भवतु, चैनीस् भाषा भवतु, जापानीस् लाङ्ग्वेज् भवतु, रूसियन् भाषा भवतु। अतः एताः भाषाः वैदेशिकभाषाः ताः भाषा अपि अस्माकं भारते प्रचलन्ति एव। अत्रापि संशयः नास्ति एव। अतः अस्माकं भारते नाम यः कापि कथितभाषाः सन्ति तासु भाषासु केवलं 37 भाषाः सन्ति केवलम् अणभारतीयाः एव। येषु अस्माकं नाम 782 भाषातः केवलं 15 भाषाः एतादृशाः सन्ति यया भाषया वयम् अस्माकं लेखनकार्यम् अधिकाधिकं चालयामः। यथा इदानीं पश्यन्तु हिंदी, गुजराटी, मराठी, पुनश्च ओडिया, बंगाली, तेलुगु, तमिल एवं प्रकारेण केवलं 15 भाषा इदानीन्तनसमये अधिकाधिक अस्माकं लेखने प्रयोगः भवति। पुनश्च अस्माकं 343 एतत् किञ्चित् आर्टिकल् स्मरणे स्थापयन्तु। 343 पुनश्च 343A अत्र लिखितम् अस्ति। ए तु नास्ति, एक इति लिखितम् अस्ति, 1 इति लिखितम् अस्ति। 343 343(1) मध्ये अस्माकं राजभाषा हिंदी पुनश्च अस्माकं देशस्य लिपि अपि देवनागरी इति निर्दिष्टम् अस्ति। एवं प्रकारेण सामान्यरूपेण लिखितम् अस्ति। पुनश्च अस्माकम् अष्टमनुच्छेदे अपि 22 भाषाः शास्त्रीयभाषा अथवा अस्माकं देशस्य भाषा इति अपि तत्रापि लिखितम् अस्ति। एतत् बिन्दुद्वयं किञ्चित् भवन्तः स्मरणे स्थापयन्तु। परीक्षासु बहुवारम् आगच्छति एव। अधिकाधिकः 343 पुनश्च 343(1) 343 तः
351 एवमपि किञ्चित् स्मरणे स्थापयन्तु यत्र केवलं भाषाणां सम्पर्के एव लिखितम् अस्ति। आर्टिकल् 343 तः 351 पर्यन्तं केवलं भाषासम्पर्के लिखितम् अस्ति। तत्र 343 मध्ये केवलं हिन्दीभाषा अस्माकं राजभाषा, पुनश्च तत्र देवनागरी लिपि अस्माकं राजलिपि इति तत्र निर्धारितम् अस्ति। अग्रे गच्छामः एव भाषासम्पर्के इदानीं चर्चां कुर्मः, तदुपरान्त एव संस्कृतं प्रति गच्छामः। भाषाशब्दं यदि पश्यामः चेत् भाषाशब्दः संस्कृतभाषया भास् धातुतः एव निष्पन्नः भवति। संशयः एव नास्ति एव, संस्कृतभाषायाः भास् शब्दतः एव भाषाशब्दः निष्पन्नः भवति। भाव अभिव्यक्तेः मुख्यं साधनं भवति भाषा। अस्माकं भावः यत् अस्ति, अस्माकं मनसि यद् वयं चिन्तयामः, तस्य चिन्तनस्य अभिव्यक्तिनिमित्तं भाषा अत्यन्तम् आवश्यकं भवति एव। भाषां विना वयं किमपि अभिव्यक्तिः कर्तुं न पारयामः। अहं मनसि यत् चिन्तयामि तत् केवलं यदि भवतां पुरतः यदि स्थापयामि, तेन तु एव भाषावृद्धिः न भवति। तदर्थम् अहं किं करोमि नाम यत् तत्र लिखितम् अस्ति तस्य व्याख्यानमपि करोमि, येन भवन्तः सानन्दम् एतत् मम वीडियो पश्यन्ति। यदि अहं केवलम् आगत्य अत्र लिखितं भवति तदेव भवन्तः पश्यन्ति चेत् लाभः न भवति। अस्माकं भाव अभिव्यक्तिनिमित्तं भाषा मुख्यसाधनं भवति। भाषा अपि द्विधा अस्ति, एका अस्ति मौखिकभाषा, एका अस्ति लिखितभाषा। लिखितभाषाद्वारा वयं लेखनकार्यं कुर्मः, मौखिकभाषाद्वारा केवलम् अभिव्यक्ति प्रकाशयामः। तत्तु भिन्नविषयः अस्ति एव, परस्मिन् समये तेषां विषये चर्चां कुर्मः। जनानां मुख तालु आदिभ्य उच्चारण अवयभ्य समुच्चारितानां सार्थकध्वनिसमुदायानां समष्टि एव भाषा भवति। सामान्यरूपेण वक्तुं पारयामः जनानां मुख तालु आदिभ्य, अस्माकं शरीरस्य मुखं भवतु, एकवारम् एकक्षणमेव, अस्माकं शरीरस्य मुखं भवतु, तालु भवतु, एतेषाम् अङ्गानां स्पर्शद्वारा उच्चारण अवयभ्य, पुनश्च उच्चारण अवयव इत्युक्ते उच्चारण अङ्गाः, यथा जिह्वा भवतु, जिह्वाया स्पर्शं यदि दन्तं प्रति भवति, तालुं प्रति भवति, कण्ठतः यदि ध्वनिः आगच्छति, एतेषाम् उच्चारित अवयवेभ्यः समुच्चारितानां सार्थक ध्वनिसमुदायानां समष्टि एव भाषा। एतेषाम् उच्चारित अङ्गात् एव यद् ध्वनिः आगच्छति तदेव अस्माकं भाषा भवति। भाषाद्वारा व्यक्तित्वं विकासं भवति। समाजे वयं स्वतन्त्रं परिचयं प्राप्नुमः, पुनश्च सामाजिके संस्कृतेः परिचयमपि ददाति। यदि भाषां वयं पश्यामः, यस्य भाषा यावत् सुदृढा भवति, यस्य भाषा यावत् सक्रिया भवति, यावत् सम्यक् भवति, तस्य समाजे तथा एव प्रतिष्ठा प्राप्तिः भवति। यथा पश्यन्तु, हलधरदास इति अस्माकम् एकः पद्मश्रीपुरस्कारः प्राप्तः अस्ति। तस्य भाषाशैली कीदृशी अस्ति? बहवः तादृशाः जनाः सन्ति ये खलु स्वभाषाद्वारा एव समाजे प्रतिष्ठां प्राप्नुवन्ति। साहित्यनिमित्तं भारतस्य एकः एव महापुरुषः नोबेल् पुरस्कारं प्राप्तवान्। ते वर्तन्ते एव रवीन्द्रनाथ टागोर् महोदय। गीताञ्जलि इति तस्य पुस्तकम् आसीत्। पुस्तकस्य भाषाशैली कीदृशी आसीत् चिन्तयन्तु। यदर्थं स एकः एव भारतीयः यः भाषानिमित्तम् अर्थात् साहित्यनिमित्तं पुरस्कारं प्राप्तवान्। अतः वक्तुं पारयामः, भाषाद्वारा किं भवति, व्यक्तित्वस्य विकासः भवति, एकः स्वतन्त्रव्यक्तित्वस्य निर्माणं भवति, पुनश्च अपि भाषाद्वारा स्वतन्त्रपरिचयम् अपि वयं प्राप्नुमः। यदि शुद्धं भाषा वदामः चेत् समाजे सर्वे वदिष्यन्ति उत्तमजनः, साधुजनः इति। यदि कुशब्दानां प्रयोगं कुर्मः, अपशब्दानां यदि प्रयोगं कुर्मः चेत् समाजे तथैव अस्माकं स्थितिः भवति। अतः समाजे सम्यक् रूपेण स्थातुं भाषा नित्यान्त आवश्यकं भवति। सामाजिकसांस्कृतिक परिचयमपि भाषा ददाति एव। भाषासम्बन्धे मनोवैज्ञानिकानां मतं किम् अस्ति तदपि एकवारं सामान्यरूपेण अवलोकनं कुर्मः। स्वीट् महोदयस्य मतानुसारं ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणम् एव भाषा। ध्वनियुक्तं विचाराणाम् अभिव्यक्ति। यद् ध्वनियुक्तम् अस्ति तत्र यदि अस्माकं विचारः गच्छति तत्र किं भवति, अथवा सा किं भवति, भाषा भवति। अत्रापि पुनश्च द्विधा अभवत्। पुनश्च अत्रापि वक्तुं पारयामः यत् एतस्य महोदयस्य वाणीं केचन जनाः खण्डनं कृतवन्तः। यथा वयं कक्षायाम् उपविशामः, तत्र यदि केवलम् उत्पीठिकायाः उपरि यदि हस्तताडनं कृत्वा यदि शब्दं कुर्मः, तेन अपि कश्चन यदि अस्मान् पश्यति
तत्र भाषा भवति वा सामान्य ओडिया भाषा वदामि क्लास रे मैंने बसचंती से समय जदि आम बेंच को बाड़े कि गोटे पिला को डाकिले बेंच को ठक ठक कले हाथ द्वारा जहाँ द्वारा कि गोटे पिला आमको पछक बोलिकी देखिला तो एथिरे मध्य कौन होइछि ना भाव विनिमय होछि ताले आकु भाषा कहवा कि तो यही स्वीट महोदय वाक्य किछि लोक खंडन करथिले। परवर्ती समय रे प्लाटो महोदय से किम आसीत् चिंता आत्मनः नीरव वार्तालापः किंतु तदा सदैव मुखे यदा तदैव मुखे आयाति तदा सा भाषा भवति। वयं यत् चिन्तयामः तद् किं भवति आत्मनः नीरव वार्तालापः। वयं मनसि यत् चिन्तनं कुर्मः तद् किं भवति आत्मनः नीरव वार्तालापः किन्तु तदेव यदा अस्माकं किं मुखे आगच्छति तदा सा किं भवति भाषा भवति। इत्युक्ते प्लाटो महोदयस्य कथनानुसारम् अस्माकं मनसि यत् चिन्तनं चलति तद् भवति नीरववार्तालापः किन्तु समानरूपेण यदा अस्माकं तदेव मुखे आगच्छति तदेव सा एव भाषा भवति। अर्थात् शिक्षकः प्रश्नं पृच्छति इदानीं शिक्षकः प्रश्नं पृच्छति भारतस्य राष्ट्रपतिविषये अस्माकं वयम् उत्तरं न जानीमः अतः किं कुर्मः किञ्चित् मनसि चिन्तनं कुर्मः तदुपरान्त एव किं कुर्मः तस्य उत्तरं एव मुखेन वयं वदामः तदेव भवति भाषा। सामान्य रूपरे यदि ओडिया कहवा प्लाटो महोदय कथन अनुसार होउछि जदि गोटे व्यक्ति मनरे कि चिंता करुछि जेपरिक आम मैंने कहीपर शिक्षक हठात क्लास को आसिके पचारे भारतर पूर्व भारत विषय आमको किसी प्रश्न कले से मनकर आसी क्लास को पूर्व भारत विषय प्रश्न कर आम पूर्व भारत विषय मन मन भितर चिंता कले पूर्व भारत में क्यों क्यों राज्य जाऊँगी यही सब विषय चिंता कले एवं सामान रूप से जिते आम से विषय क्लास उपस्थापन कले ताहा भाषा हो गला। दंडीकर वाक्य रही आचार्य दंडे वर्तन्ते एव वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। आचार्य दंडीकर परिभाषा रही वाचामेव प्रसादेन लोकयात्रा प्रवर्तते। यदि आम सम्यक जदि कथाटी रही सम्यक रूपेण यदि वयं वदामः तर्हि अस्माकं लोकयात्रा प्रवर्तते संसारे अपि अस्माकं सम्यक रूपेण जीवनयापनम् अपि भवति। संस्कृत भाषा विषये यदि पश्यामः सामान्य रूपेण संस्कृतं भारतस्य जगतः वा सर्वासु एका प्राचीनतमा भाषा अस्ति। अस्माकं संसारस्य विश्वस्य सर्वप्राचीनतम भाषा विषये यदि चर्चां कुर्मः तत्र सर्वप्राचीनतम भाषा भवति संस्कृत भाषा। सुरभारती भारती सुरभारती अमरभारती अमरवाणी सुरवाणी निर्वागवाणी गिर्वाणी देववाणी देवभाषा संस्कृतवात् दैवीवाक् इत्यादिभिः नामाभिः एषा प्रसिद्धा अस्ति। संस्कृत भाषा विविधा नामानि सन्ति। केचन देवभाषा इति वदन्ति केचन भारती सुरभारती इति वदन्ति अमरभारती अमरवाणी सुरवाणी देववाणी दैवीवाणी गिर्वाणभारती एवं प्रकारेण संस्कृतभाषायां बहव्यः नामानि सन्ति एव। अतः एतेषां नामानां प्रयोगद्वारा किं भवति संस्कृतभाषा विश्वेषु परिचिता भवति एव। संस्कृतं नाम दैवीवाक् अन्व आख्यायाः महर्षिभिः इति कवेः दण्डिनः बहु प्रसिद्धम् उक्ति अस्ति। महर्षि दण्डेः विषये एव महर्षि दण्डी काव्यादर्शे एव स्वस्य नाम संस्कृतभाषाविदे विषये वदति संस्कृतं नाम दैवीवाक्। दैवीवाक् इत्युक्ते देवानां वाणी इति वदति अन्वाख्यातः महर्षिभिः पुनः एतस्य व्याख्यानं महर्षिद्वारा अपि भवति इति तेषाम् उक्तिः आसीत् एव। संस्कृतभाषायाः महत्त्वम् एकवारं पश्यन्तु। संस्कृतभाषा भारतीयभाषाणां जननी अस्ति संशयः नास्ति एव। भाषापरिवारसम्पर्के स्वतन्त्र वीडियो अहं निर्मितवान् तत्र भवन्तः द्रष्टुम् अर्हन्ति एव। भारतीयभाषाः द्विधा अस्ति एव आर्यभाषा पुनश्च द्राविडभाषाः। आर्यभाषा मध्ये बंगाली ओडिया अहमिया एताः भाषा आगच्छन्ति किन्तु द्राविडभाषा मध्ये तमिळ् तेलुगु कन्नड एताः चतस्रः भाषा एव मलयालम् एताः चतस्रः भाषा एव आगच्छन्ति। अतः एतासां द्राविडभाषाणाम् एषा किं भवति पोषणी भवति संस्कृतभाषा। आर्यभाषाणाम् इत्युक्ते बंगाली ओडिया अहमिया एतासां भाषाणां संस्कृतभाषा जननी अस्ति। अर्थात् एतासु भाषासु ये शब्दाः सन्ति ताः ते शब्दाः संस्कृतभाषातः एव गच्छन्ति।
भारतस्य प्रतिष्ठां यदि वयं पश्यामः, भारतस्य प्रतिष्ठां सर्वदा अधिकं ध्यानं स्वीकरोति एव भारतस्य वेदाः, पुराणानि, धर्मशास्त्र इत्यादि। अतः अस्माकं देशस्य वेदाः, पुराणानि, धर्मशास्त्रादि अपि अस्माकं संस्कृतभाषया एव सन्ति एव, संशयः नास्ति। चत्वारः वेदाः सन्ति, ऋग्वेद, सामवेद, यजुर्वेद, अथर्ववेद। अतः चत्वारः वेदाः अपि संस्कृतभाषायाम् एव सन्ति एव। पुनश्च पुराणानि, अष्टादश पुराणानि, पुराणानां रचयिता व्यासदेवः, पुराणानाम् अपि रचनाकारः व्यासदेवः संस्कृतभाषा एव पुराणानां रचनां कृतवान्। धर्मशास्त्रादिग्रन्थाः अपि नाम षड् आस्तिकदर्शनं, त्रीणि नास्तिकदर्शनानि, सर्वाणि दर्शनानि अपि संस्कृतभाषया एव सन्ति। तद् बौद्धदर्शनं भवतु, जैनदर्शनं भवतु, योगदर्शनं भवतु, यत्किमपि दर्शनं भवतु, सर्वम् अस्माकमेव संस्कृतभाषया एव निहिताः सन्ति। संस्कृतस्य भाषासाहित्यं, व्याकरण इत्यादि सुसमृद्धं वर्तते। अत्रापि संशयः नास्ति। अस्माकं साहित्यग्रन्थान् पश्यन्तु, रघुवंशं पश्यन्तु, कुमारसम्भवं पश्यन्तु, पुनश्च अभिज्ञानशाकुन्तलं पश्यन्तु, व्याकरणादिशास्त्रं अष्टाध्यायी पाणिनिव्याकरणं पश्यन्तु, लघुसिद्धान्तकौमुदी, सिद्धान्तकौमुदी, यत्किमपि ग्रन्थं भवन्तः द्रष्टुम् अर्हन्ति, संस्कृतस्य साहित्यं, व्याकरणं द्वयमेव सुसमृद्धम् एव वर्तन्ते। तदुपरान्त अस्ति एव वैदिक आध्यात्मिकज्ञानादि अत्रापि निहितानि सन्ति। अस्माकं संस्कृते बौद्धिक इत्युक्ते बुद्धिशक्तेः, चिन्तनशक्तेः, पुनश्च आध्यात्मिकशक्तेः, बौद्धिक आध्यात्मिकशक्ति इत्यादि अपि अत्र निहितानि सन्ति। धर्म, अर्थ, काम, मोक्ष आत्मक चतुर्विध पुरुषार्थ चतुष्टय अपि अत्रापि निहितानि सन्ति। यदि धर्मं कर्तुं कश्चन इच्छति तर्हि धर्मनिमित्तं किं करणीयं तदपि अत्र निहितम् अस्ति। काम मोक्षादिनिमित्तमपि उत्तममार्गः अपि अत्रापि लिखितानि सन्ति। संस्कृते एव भारतीयसंस्कृतिः निहितम् अस्ति। अस्माकं संस्कृतसाहित्ये एव अस्माकं भारतीयसंस्कृतिः अपि निहितम् अस्ति। संशयः नास्ति। अस्माकं यत्किमपि पर्वणः भवन्तु तत्सर्वम् अस्माकं संस्कृतेन सह एव संश्लिष्टाः सन्ति। रामनवमी भवतु, दीपावली भवतु, होलिका उत्सवः भवतु, प्रत्येकपर्वणः एव अस्माकं संस्कृतेन सह एव संश्लिष्टः अस्ति। अत्र संशयः एव नास्ति। इतोपि चरित्रनिर्माणाय अपि अत्र उत्तमानि वाक्यानि सन्ति। यथा मातृवत् परदारेषु परद्रव्येषु लोष्ठवत्, आत्मवत् इह पश्यति आत्मवत्, एवं प्रकारेण बहूनि सुभाषितानि अपि सन्ति। अर्थात् मातृवत् परदारेषु इत्युक्ते अन्यपत्नीं दृष्ट्वा यः मातावत् पश्यति, परद्रव्येषु लोष्ठवत्, अपरस्य द्रव्यं दृष्ट्वा यः पस्तरखण्डमेव चिन्तयन्ति, तादृशानि चिन्तनानि अपि अस्माकं संस्कृतसाहित्ये निहितानि सन्ति। परवर्ती समये यदि पश्यन्ति चेत् वैज्ञानिकी भाषा इत्युक्ते पुनश्च सङ्गणकस्य कृते एषा सम्यक् भाषा, उत्तमभाषा इति 1985 तमवर्षे एव रिक् ब्रिक्स् महोदय वदन्ति, संस्कृतभाषा विश्वस्य कृते एका उत्तमभाषा, एषा वैज्ञानिकी भाषा इति। कः वदति? रिक् ब्रिक्स् महोदय वदति, सङ्गणकाय उपयुक्ता भाषा एषा इति। संस्कृतस्य महत्त्वं दृष्ट्वा स्वस्य भाषामाध्यमेन एव मार्क्स् मुलर् महोदयः 1857 तमवर्षे एव अस्माकं ऋग्वेदस्य अनुवादम् एव कृतवान्। 1857 तमवर्षे एव संस्कृतस्य ऋग्वेदः यदस्ति तस्य अनुवादम् एव आङ्ग्लभाषया एव कृतवान्। तस्मिन् काले 18 शताब्द्याम् एव अस्माकं भारतस्य शिक्षाक्षेत्रे महति परिवर्तनं भवति। प्रश्नः कदाचित् भवति एव, कदा भारतस्य शिक्षाक्षेत्रे महत् परिवर्तनं जातं, तत्र वयं लेखितुं पारयामः। 1857 तमवर्षे एव 18 शताब्द्याम् 1857 तमवर्षे तु ऋग्वेदस्य अनुवादं भवति। 18 शताब्द्याम् एव अस्माकं भारते शिक्षाक्षेत्रे महति परिवर्तनं भवति। तस्मिन् काले एव मार्क्स् मुलर् महोदयः ऋग्वेदस्य एव अनुवादं करोति। महान् भाषावैज्ञानिकः विल्सन् महोदयः प्रतिष्ठितजनः आसीत् एव। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृति तथा एवं प्रकारेण अपि वाक्यानि अपि तेन उक्तानि एव। अर्थात् भारतस्य प्रतिष्ठे द्वे के इति प्रश्नं कदाचित् आगच्छति, अथवा भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा एतद् वाक्यं केन उक्तम् इति कदाचित् प्रश्नः आगच्छति चेत् तत्र वयं वक्तुं पारयामः विल्सन् महोदयः एव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा एवं वाक्यम् उक्तवान्।
तदुपरान्त इतोपि कश्चन चार्ल्स् विल्किन्स् महोदयः 1785 तमवर्षे एव श्रीमद्भगवद्गीतायाः अनुवादम् एव करोति। प्रश्नः भवितुम् अर्हति, कः गीतायाः आङ्ग्लोनुवादं कृतवान् अथवा चार्ल्स् विल्किन्स् महोदय कस्य अनुवादं कृतवान्? अतः किञ्चित् स्मरणे तत् स्थापयन्तु एव। 1785 मिते वर्षे एव श्रीमद्भगवद्गीतायाः चार्ल्स् विल्सन् महोदयः अनुवादं करोति। भारतस्य संविधानकारः, पुरातनप्राचीनसंविधानकारः मनुः एव स्वस्य मनुस्मृतिमध्ये वदति, एतद्देश प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्या सर्वमानवाः। अत्र मनुस्मृतिमध्ये अपि लिखितम् अस्ति, एतस्मात् प्रदेशात् एतस्मात् देशात् अन्यदेशाः सृष्टिः भवन्ति, अत्र समागत्य एव अन्यजनाः अपि शिक्षाग्रहणं कुर्वन्ति। संशयः नास्ति, पाकिस्तान् देशं पश्यन्तु, अफ्गानिस्तान् देशं पश्यन्तु, बाङ्ग्लादेशं पश्यन्तु, एते सर्वे देशाः भारतात् एव सृष्टिः जाताः एव। पुनश्च लण्डन् मध्ये सेण्ट् जेसेफ् विद्यालये प्राथमिककक्षातः निर्बन्धविषयत्वेन संस्कृतं पाठनीयं भवति। लण्डन् मध्ये सेण्ट् जेसेफ् विद्यालयः अस्ति, तत्र लघुबालानां कृते प्रथमकक्षातः एव संस्कृतस्य कक्षा चलति, तत्र संस्कृतं ते पाठयन्ति। ते संस्कृतस्य तत्र तथा महत्त्वम् अवगच्छन्ति, तस्य महत्त्वम् अवगम्य एव ते संस्कृतभाषां तत्र एव पाठयन्ति। अतः एवं प्रकारेण वयं वक्तुं पारयामः, सामान्यरूपेण संस्कृतस्य महत्त्वं सम्पूर्णभारतवर्षे न, पूर्णतया विश्वे एव एतस्य महत्त्वम् अस्ति। इतोपि अस्ति, संस्कृतम् अस्माकं प्राचीनतमभाषा। भाषावैज्ञानिकानां मतानुसारं यदि पश्यामः, भारतीय यूरोपीयभाषापरिवारे अपि पश्यामः चेत् संस्कृतभाषा एव अस्माकं प्राचीनतमभाषा भवति एव। सांस्कृतिकभाषा इति वक्तुं शक्नुमः, यत्र सांस्कृतिकविषयाः सन्ति, यथा उदारचरितानां तु वसुधैव कुटुम्बकं। नाम एतादृशचिन्तनं विश्वस्य अन्य कुत्रापि अन्य कस्यामपि भाषायामपि नास्ति। सर्वत्र उदारचरितानां तु वसुधैव कुटुम्बकम् इति कुत्रापि चिन्तनं नास्ति। सर्वे तु इदानीं केवलं व्यवसायरूपेण पश्यन्ति, केवलं संस्कृतभाषामध्ये एव उदारचरितानां तु वसुधैव कुटुम्बकं, समग्र विश्वः एकः परिवारः इति चिन्तनं संस्कृतभाषामध्ये एव सन्ति। सर्वे भवन्तु सुखिनः, कः अपि इदानीं न चिन्तयन्ति यत् सर्वेषां सुखं भवतु इति, किन्तु संस्कृतभाषामध्ये तादृशं चिन्तनम् अस्ति, यत्र लिखितमस्ति सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखवात् भवेत्। पुनश्च राष्ट्र एकतायाः भाषा इति कथं वयं वक्तुं पारयामः? एकात्मतास्तोत्रमध्ये अस्ति, एकस्मिन् राष्ट्रे एव एतत् कथं सर्वान् राज्यान् एकस्मिन् सूत्रे एव बन्धनं कृत्वा स्थापयति। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका, वैशाली द्वारिका धेय पूरी तक्षशिला गया, प्रयाग पाटलीपुत्रं विजयानगरं महत्, इन्द्रप्रस्थं सोमनाथ तथा अमृत सर्वप्रियम्। इत्युक्ते वक्तुमत्र वयं पारयामः, अत्र संस्कृतं किमिति लिखितमस्ति इत्युक्ते समग्र भारतम् एकस्मिन् सूत्रे एव, एकात्मतास्तोत्रे इत्युक्ते अत्र सम्पूर्णं भारतं, तत् अयोध्या भवतु, मथुरा भवतु, अयोध्या उत्तरप्रदेशे अस्ति, मथुरा तदपि प्रायः देहली उत्तरप्रदेशे बोर्डर् मध्ये एव अस्ति। अतः सम्पूर्णम् अस्माकं भारतम् एकसूत्रेणैव बन्धनं कृत्वा स्थापयति। अतः एषा अपि एकम् उत्तमं चिन्तनम् अस्ति, यदर्थं भारतस्य एकं राष्ट्र एकतायाः भाषा इति वयं वक्तुं पारयामः एव। इदानीं केचन प्रश्नाः सन्ति, तेषां वयम् अभ्यासं कुर्मः। मनोवचनम् अस्ति, एतद्देशः प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्यां सर्वमानवः। अनेन संस्कृतं कीदृशी भाषा इति वयं जानीमः। प्राचीनतम सांस्कृतिकी भाषा, राष्ट्रीय एकतायाः भाषा किमपि न। इदानीं पर्यन्तं ये केपि एतत् पश्यन्ति ते कृपया एतस्य उत्तराणि अपि लिखन्तु, अधिकाधिकसम्भवः भवति, एतादृशाः प्रश्नाः अपि परीक्षासु भविष्यन्ति एव। मनोवचनं यदस्ति, एतद्देशः प्रसूतस्य सकाशात् अग्रजन्मनः स्वं स्वं चरित्रं शिक्षरन् पृथिव्या सर्वमानवः। अनेन संस्कृतभाषा कीदृशी भाषा इति वयं जानीमः, प्राचीन सांस्कृतिक राष्ट्रीयकतायाः किमपि न। वदामः चेत् अनेन वयं ज्ञातुं पारयामः, एषा अस्माकं राष्ट्र एकतायाः भाषा इति वक्तुं पारयामः। सम्पूर्णराष्ट्रम् एषा भाषा एकसूत्रेण बन्धनं कृत्वा स्थापयति, अतः एषा अस्माकं राष्ट्रीय एकतायाः भाषा इति वक्तुं शक्नुमः एव। अर्थात् एतस्मात् प्रदेशात्, एतस्मात् देशात् अन्ये सर्वे अपि सृष्टिः भवन्ति, अतः सर्वान् एकस्मिन् राष्ट्रीयसूत्रे एव बन्धनं करोति।
परवर्ती प्रश्नः अस्ति संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः इति कस्य बहुप्रसिद्धा उक्तिः अस्ति। एतत् उक्तिः कस्य भवति? संस्कृतं नाम दैवीवाक् इति। आचार्यदण्डी प्लाटो, चम्स्की, स्वीट् एते च त्रयः यदि पश्यन्ति चेत् एते त्रयः भवन्ति पाश्चात्यभाषामनोवैज्ञानिकाः। बहु उत्तममनोवैज्ञानिकाः नास्ति तत्र संशयः, किन्तु पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति संस्कृतं नाम दैवीवाक् अन्वाख्याता इति महर्षिभिः आचार्यदण्डिभिः एव उक्तमेव। एतत् उक्तिः भवति आचार्यदण्डिनः एव। ये केपि उत्तरं जानन्ति उत्तरं स्वस्य कामेण्ट् बाक्स् मध्ये लेखितुं पारयन्ति एव। निम्नलिखितेषु का उक्तिः उत्तमचरित्रनिर्माणाय सहायिका भवति? उत्तमचरित्रनिर्माणार्थं का उक्तिः सहायिका भवति इति प्रश्नः अस्ति एव अत्र। उत्तमचरित्रनिर्माणार्थं विद्या ददाति विनयं, वसुधैव कुटुम्बकं, मातृवत् परदारेषु उपरोक्त सर्वम्। उत्तमचरित्रनिर्माणार्थम् अत्र सम्यक् वाक्यं भवति मातृवत् परदारेषु इति। यतो विद्यासम्पर्की अस्ति, वसुधैव कुटुम्बकं राष्ट्रैकतायाः अस्ति, अतः एतद् द्वयं न भवति, अतः चतुर्थपि न भवति, अतः सम्यक् उत्तरम् अत्र अस्ति मातृवत् परदारेषु इति। परवर्ती प्रश्नं पश्यन्तु। प्राक् संस्कृतपठनस्य मुख्यं लक्ष्यं किम् आसीत्? धनोपार्जनं, मोक्षप्राप्ति, पुरुषार्थचतुष्टयम्, उपरोक्त सर्वमेव। पूर्वम् अस्माकं संस्कृतशिक्षणस्य अथवा संस्कृतपठनस्य मुख्यं लक्ष्यम् आसीत् पुरुषार्थचतुष्टयं। पुरुषार्थचतुष्टयसिद्धिनिमित्तमेव वयं पूर्वं संस्कृतं पठन्तः आसन्। धनोपार्जनम् इदानीन्तनजनानाम् एव लक्ष्यम् अस्ति, अहं संस्कृतं पठामि, तदुपरान्त अहं पुनश्च विद्यालयेषु शिक्षकतां करिष्यामि, इदानीन्तनजनानां लक्ष्यम् अस्ति। मोक्षप्राप्ति पुरुषार्थचतुष्टयस्य एव कश्चन अङ्गः अस्ति, अतः सम्यक् उत्तरम् अस्ति अत्र पुरुषार्थचतुष्टयम्। डेस् मुख्य साधनं भाषा। परवर्ती प्रश्नः अस्ति डेस् मुख्य साधनं भाषा। भावग्रहणे, विषयग्रहणे, भाव अभिव्यक्ति किमपि न। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति भाव अभिव्यक्ति एव मुख्य साधनं भवति भाषा। भावग्रहणाय किमपि वयं कर्तुं शक्नुमः, किन्तु भाव अभिव्यक्तिनिमित्तमेव भाषा अत्यन्ती आवश्यका भवति एव। सर्वासां भारतीयभाषाणां जननी का? ओडिया, हिंदी, संस्कृतं न किमपि। वक्तुं पारयामः एव, अत्र सम्यक् उत्तरं भवति सर्वासां भारतीयभाषाणां जननी संस्कृतमेव भवति। परवर्ती प्रश्नः अस्ति व्यक्तित्वविकासाय भाषा सहायिका भवति। भवान् भवति कियत् समर्थनं करोति? पूर्णसहमतं, सामान्यम्, असहमतः, वक्तुं न शक्नोमि। व्यक्तित्वविकासाय भाषा सहायिका भवति। अहम् एतत् पूर्णरूपेण सहमतम् अस्मि, अतः सम्यक् उत्तरम् अत्र भवति ऑप्शन ए। भवन्तः कियत् चिन्तयति तद् मुख्यं नास्ति, तत्र उत्तरं भवति परीक्षकः किं चिन्तयति, अतः पूर्णसहमतमेव तत्र लेखनीयं। ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणम् एव भाषा। कस्य उक्ति? ध्वन्यात्मक ये शब्दाः सन्ति तेषाम् एव विचाराणाम् एव प्रकटीकरणम्। एतत् कस्य उक्ति अस्ति? आचार्यदण्डी, प्लाटो, चम्स्की, स्वीट्। यदि सम्यक् उत्तरम् अत्र ये जानन्ति वक्तुम् अर्हन्ति एव, अत्र सम्यक् उत्तरं भवति प्लाटो एव वदति। ध्वन्यात्मक ये शब्दाः सन्ति, क्षम्यताम्, अत्र तु समीचीनम् उत्तरं भवति स्वीट् महोदयस्य वाक्यम् एतत् आसीत् ध्वन्यात्मकशब्दैः विचाराणां प्रकटीकरणम् एव भाषा इति। परवर्ती समये स्वीट् महोदयस्य एव वाक्यस्य एव खण्डनं करोति प्लाटो महोदय एव। सङ्गणकाय संस्कृतम् उपयुक्ता भाषा इति केन उक्तं? सङ्गणकाय संस्कृतम् उपयुक्ता भाषा इति कः वदति? सम्यक् उत्तरं जानन्ति ये वक्तुम् अर्हन्ति एव। सङ्गणकाय उपयुक्ता भाषा का अस्ति? लॉर्ड मेकाल्, रिक् ब्रिक्स्, चार्ल्स् राल्टन्, कोऽपि न। लॉर्ड मेकाल् महोदय तु एव मेकाल् शिक्षया प्रारम्भं भारतवर्षे 18 शताब्द्याम् एव करोति। अत्र सम्यक् उत्तरं भवति रिक् ब्रिक्स् महोदय। रिक् ब्रिक्स् महोदय 1985 तमे वर्षे एव सङ्गणकाय संस्कृतम् एका उपयुक्ता भाषा इति वदति। परवर्ती प्रश्नः अस्ति कः ऋग्वेदस्य एव अनुवादं कृतवान्? मार्क्स् मुलर् महोदय, विल्सन् चर्चिल्, पुनः चार्ल्स् विल्किन्स्, पुनश्च कोऽपि न। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति ऋग्वेदस्य अनुवादकारः भवति मार्क्स् मुलर् महोदय एव ऋग्वेदस्य अनुवादं करोति। चार्ल्स् विल्सन् महोदय वदन्ति यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा विल्सन् महोदयस्य उक्तिः अस्ति। चार्ल्स् विल्किन्स् महोदयस्य उक्तिः भवति उक्तिः तु नास्ति, एते गीतायाः अनुवादम् एव कृतवान् एव। परवर्ती प्रश्नं प्रति गच्छामः। भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा इति केन उक्तं?
आचार्य दण्डी, प्लाटो, चम्स्की, विल्सन्। आचार्य दण्डी, प्लाटो, चम्स्की एते तु भाषासम्पर्के एव उक्तवन्तः एव, किन्तु विल्सन् महोदय एव उक्तवान् एव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं संस्कृतभाषायां महत्त्वं पुनश्च भाषायाः महत्त्वविषये चर्चां कृतवन्तः। आशा करोमि भवन्तः अपि सकुशलम् एतत् सत्रं